ॐ अवतारिणे श्री स्वामिनारायणाय नमः। ॐ अवतारिणे श्री स्वामिनारायणाय नमः। ॐ अवतारिणे श्री स्वामिनारायणाय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालिभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्या प्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतनसन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालिभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्या प्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवै नमः। ॐ श्री स्वस्वरूपाचलस्थितयै नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री सत्शास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतनसन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालीभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्या प्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री सत्शास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय। श्री सच्चिदानन्दाय नमः। ॐ श्री साध्वीधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतन सन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालीभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्याप्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्वीधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतन सन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालिभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्या प्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री सत्शास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतनसन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालिभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्याप्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतनसन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालीभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्याप्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्त सत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतन सन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहंकृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालीभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्या प्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्त सत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतन सन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहंकृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय। श्रीमनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालिभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्या प्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकार ब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रितसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतनसन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालिभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्याप्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकारब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रुतसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतनसन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहङ्कृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः। ॐ श्री कृष्णाय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री प्रभवे नमः। ॐ श्री भक्तिधर्मात्मजाय नमः। ॐ श्री अजन्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री नारायणाय नमः। ॐ श्री हरये नमः। ॐ श्री हरिकृष्णाय नमः। ॐ श्री घनश्यामाय नमः। ॐ श्री धार्मिकाय नमः। ॐ श्री भक्तिनन्दनाय नमः। ॐ श्री बृहद्व्रतधराय नमः। ॐ श्री शुद्धाय नमः। ॐ श्री राधाकृष्णेष्टदेवताय नमः। ॐ श्री मरुत्सुतप्रियाय नमः। ॐ श्री कालिभैर्यवाद्यतिभीषणाय नमः। ॐ श्री जितेन्द्रियाय नमः। ॐ श्री जिताहाराय नमः। ॐ श्री तीव्रवैराग्याय नमः। ॐ श्री आस्तिकाय नमः। ॐ श्री योगेश्वराय नमः। ॐ श्री योगकला प्रवृत्तये नमः। ॐ श्री अतिधैर्यवते नमः। ॐ श्री ज्ञानिने नमः। ॐ श्री परमहंसाय नमः। ॐ श्री तीर्थकृते नमः। ॐ श्री तीर्थिकार्चिताय नमः। ॐ श्री क्षमानिधये नमः। ॐ श्री सदोन्निद्राय नमः। ॐ श्री ध्याननिष्ठाय नमः। ॐ श्री तपःप्रियाय नमः। ॐ श्री सिद्धेश्वराय नमः। ॐ श्री स्वतन्त्राय नमः। ॐ श्री ब्रह्मविद्याप्रवर्तकाय नमः। ॐ श्री पाषण्डोच्छेदनपटवे नमः। ॐ श्री स्वस्वरूपाचलस्थितये नमः। ॐ श्री प्रशान्तमूर्तये नमः। ॐ श्री निर्दोषाय नमः। ॐ श्री असुरगुरुवादिमोहनाय नमः। ॐ श्री अतिकारुण्यनयनाय नमः। ॐ श्री उद्धवाद्वप्रवर्तकाय नमः। ॐ श्री महाव्रताय नमः। ॐ श्री साधुशीलाय नमः। ॐ श्री साधुविप्रप्रपूजकाय नमः। ॐ श्री अहिंसयज्ञप्रस्तोत्रे नमः। ॐ श्री साकारब्रह्मवर्णनाय नमः। ॐ श्री स्वामिनारायणाय नमः। ॐ श्री स्वामिने नमः। ॐ श्री कालदोषनिवारकाय नमः। ॐ श्री शस्त्रास्त्रवसनाय नमः। ॐ श्री सद्यसमाधिस्थितिकारकाय नमः। ॐ श्री कृष्णाष्टास्थापनकराय नमः। ॐ श्री कौलदिशे नमः। ॐ श्री कलितारकाय नमः। ॐ श्री प्रकाशरूपाय नमः। ॐ श्री निर्दम्भाय सर्वजीवहितावहाय नमः। ॐ श्री सर्वजीवहितावहाय नमः। ॐ श्री भक्तिसम्पोषकाय नमः। ॐ श्री वाग्मिने नमः। ॐ श्री चतुर्वर्गफलप्रदाय नमः। ॐ श्री निर्मत्सराय नमः। ॐ श्री भक्तवर्मणे नमः। ॐ श्री बुद्धिदात्रे नमः। ॐ श्री अतिपावनाय नमः। ॐ श्री अबुद्धिहृते नमः। ॐ श्री ब्रह्मधामदर्शकाय नमः। ॐ श्री अपराजिताय नमः। ॐ श्री आसमुद्रान्तसत्कीर्तये नमः। ॐ श्री श्रितसंश्रुतिमोचनाय नमः। ॐ श्री उदाराय नमः। ॐ श्री सहजानन्दाय नमः। ॐ श्री साध्विधर्मप्रवर्तकाय नमः। ॐ श्री कन्दर्पदर्पदलनाय नमः। ॐ श्री वैष्णवक्रतुकारकाय नमः। ॐ श्री पञ्चायतनसन्मानाय नमः। ॐ श्री नैष्टिकव्रतपोषकाय नमः। ॐ श्री प्रगल्भाय नमः। ॐ श्री निःस्पृहाय नमः। ॐ श्री सत्यप्रतिज्ञाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री अरोषणाय नमः। ॐ श्री दीर्घदर्शिने नमः। ॐ श्री षडुर्मी विजयक्षमाय नमः। ॐ श्री निरहंकृते नमः। ॐ श्री अद्रोहाय नमः। ॐ श्री ऋजुवे नमः। ॐ श्री सर्वोपकारकाय नमः। ॐ श्री नियामकाय नमः। ॐ श्री उपशमस्थितये नमः। ॐ श्री विनयवते नमः। ॐ श्री गुरुवे नमः। ॐ श्री अजातवैरिणे नमः। ॐ श्री निर्लोभाय नमः। ॐ श्री महापुरुषाय नमः। ॐ श्री आत्मदाय नमः। ॐ श्री अखण्डितार्षमर्यादाय नमः। ॐ श्री व्याससिद्धान्तबोधकाय नमः। ॐ श्री मनोनिग्रहयुक्तिज्ञाय नमः। ॐ श्री यमदूतविमोचकाय नमः। ॐ श्री पूर्णकामाय नमः। ॐ श्री सत्यवादिने नमः। ॐ श्री गुणग्राहिणे नमः। ॐ श्री गतस्मयाय नमः। ॐ श्री सदाचारप्रियतराय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सर्वमङ्गलसदृप नानागुणविचेष्टिताय नमः।